सर्वती साक्षिभूतं भावातीतं त्रिगुणरहितं सद्गुरुं तं नमामि। ज्ञानमावाहनं सिंहासनं पादं च देवम् आर्यमाचमनीयं च सानं पञ्चामृतैः शुद्धोदकं वस्त्रयुग्मं यज्ञसूत्रं विभूषणं विलेपनं साक्षतां च पुष्पं स्वर्णनिर्मितं धूपं दीपं च नैवेद्यं पानीयं फलमेव च ताम्बूलं दक्षिणादित्यं मन्त्रपुष्पं प्रदक्षिणं नमस्कारं देशिकेन्द्र मया तुभ्यं निवेदयेत् कृपया गृह्यतां स्वामिन् न्यूनाधिक्यं न चिन्तया लघुपूजा कृष्णनिजन्मना रचितं सोऽपूर्णामिदमोक्षकरं परम्। बालाजी राजयोगेन्द्र पादतीर्थ प्रसादितं लब्धज्ञान प्रसिद्धार्थ भक्ताभीष्ट फलप्रदम् अचलबोध प्रवक्ताय मुनिरत्नार्य गुरुं भजे अस्मद्गुरु समारंभं कृष्ण सान्दीपम्।